ओम प्रथमोऽध्यायः समाधिपादः अथ योगानुशासनं योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुस्वरूपेऽवस्थानं वृत्तिसारूप्यमितरत्र वृत्तयः पञ्चतयः क्लिष्टाः प्रमाणविपर्ययविकल्पनिद्रास्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम् शब्दज्ञानानुपाति वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बनवृत्तिर्निद्रा अनुभूतविषया सम्प्रमोषस्मृतिः अभ्यासवैराग्याभ्यान्तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालानैरन्तर्यसत्कारसेवितो दृढभूमिः दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यं तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यं वितर्कविचारानन्दास्मितारूपानुगमात् संप्रज्ञातः विरमप्रत्ययाभ्यासपूर्वसंस्कारशेषोऽन्यः भवप्रत्ययो विदेह प्रकृतिलयानां शिरद्धवीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषां तीव्रसंवेगानामासन्नः मृदुमध्याधिमात्रत्वात् ततोऽपि विशेषः ईश्वरप्रणिधानात् वा क्लेशकर्मविपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः तत्र निरतिशयं सर्वज्ञबीजं सपूर्वेषामपि गुरुः कालेनानवच्छेदात् तस्य वाचकः प्रणवः तज्जपस्तदर्थभावनं ततः प्रत्यक्चेतनाधिगमोऽप्यन्तरायाभावश्च व्याधिस्त्यानसंशयप्रमादालस्य विरतिभ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः दुःखधर्मनस्यङ्गमे जयत्वश्वासप्रश्वासविक्षेपसः भुवः तत्प्रतिषेधार्थमेकतत्वाभ्यासः मैत्रीकरुणामुदितोपेक्षानां सुखदुःखपुण्यपुण्यविषयाणां भावनातश्चित्तप्रसादनं प्रच्छर्दनविधारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसस्थितिनिबन्धनी विशोका वा ज्योतिष्मती वीतरागविषयं वा चित्तं स्वप्ननिद्राज्ञानालम्बनं वा यथाभिमतद्योनात्वा परमानुपरममहत्वान्तोऽस्य वशीकारः क्षीणवृत्तेरभिजातस्येव मनेर्ग्रहीतृग्रहणग्राह्येषु तत्स्ततदञ्जनता समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः संकीर्णसवितर्कसमापत्तिः
स्मृति परिशुद्धौ स्वरूप शून्ये वार्थमात्र निर्भासा निर्वितर्का एतयैव स विचारा निर्विचारा च सूक्ष्म विषया व्याख्याता सूक्ष्म विषयत्वं च लिंग पर्यवसानम् ता एव स बीजः समाधिः निर्विचार वैशारद्येद्यात्म प्रसादः ऋतंभरा तत्र प्रज्ञा श्रुतानुमान प्रज्ञाभ्यामन्य विषया विशेषार्थत्वात् तज्जसंस्कारोऽन्य संस्कार प्रतिबंधी तस्यापि निरोधे सर्वनिरोध निर्बीज समाधिः द्वितीयोऽध्यायः साधनपादः तपस्वाध्यायेश्वर प्रणिधानानि क्रिया योगः समाधि भावनार्थः क्लेशतनुकरणार्थश्च अविद्यास्मितारागद्वेषाभिनिवेशाः क्लेशाः अविद्या क्षेत्रमुत्तरेशं प्रसुप्ततनुविच्छिन्नोद्धाराणाम् अनित्याशुचि दुःखानात्मसु नित्यशुचि सुखात्मख्यातिरविद्या दृक्दर्शन शक्योरेकात्मते वास्मिता सुखानुशयी रागः दुःखानुशयी द्वेषः स्वरसवाही विदुषोऽपि तथारूढोऽभिनिवेशः ते प्रतिप्रसवहेयाः सूक्ष्माः ध्यनहेयास्तद्वृत्तयः क्लेशमूलः कर्माशयो दृष्टादृष्टजन्म वेदनीयः सतिमूले तद्विपाको जात्यायुर्भोगाः ते ह्लादपरितापफलाः पुण्यपुण्यहेतुत्वात् परिणामतापसंस्कार दुःखैर्गुणवृत्तिविरोधात् दुःखमेव सर्वं विवेकिनः हेयं दुःखमनागतं द्रष्टृदृश्ययो संयोगो हेयहेतुः प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम् विशेषा विशेषलिंगमात्रलिंगानि गुणपार्वाणि द्रष्टादृशिमात्र शुद्धोऽपि प्रत्ययानुपश्यः तदर्थ एव दृश्यस्यात्मा कृतार्थं प्रतिनष्टमप्यनष्टं तदन्यसाधारणत्वात् स्वास्वामि शक्त्यो स्वरूपोपलब्धि हेतु संयोगः तस्य हेतुरविद्या तदभावात् संयोगाभावो हानन्तदृशेः कैवल्यम् विवेकाख्यातिरविप्लवाहानोपायः तस्य सप्तधा प्रन्तभूमिः प्रज्ञा यो गंगानुष्ठानादशुद्धिक्षये ज्ञानदीप्तिराविवेकख्यातेः यमनियमासन प्राणायाम प्रत्याहार धारणाध्ययन समाधयोष्टाङ्गानि अहिंसा सत्यास्तेय ब्रह्मचर्य परिग्रह यमाः जाति देश काल समयानवच्छिन्ना सार्वभौम महाव्रतम् शौच संतोष तपस्वाध्यायेश्वर प्रणिधानानि नियमाः वितर्क बाधने प्रतिपक्ष भावनम् वितर्काहिंसादयः कृतकारितानुमोदिता
लोभ क्रोध मोह पूर्वक मृदु मध्याधिमात्र दुःखा ज्ञानानंत फला इति प्रतिपक्ष भावनम् अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः सत्य प्रतिष्ठायां क्रियाफलाश्रयत्वम् अस्तेय प्रतिष्ठायां सर्वरत्नोपस्थानम् ब्रह्मचर्य प्रतिष्ठायां वीर्यलाभः अपरिग्रहस्थैर्ये जन्म कथन्ता संबोधः शौचात् स्वंगजुगुप्सार परैरसंसर्गः सत्वशुद्धि सौमनस्यैकाग्र्येन्द्रियजयात्म दर्शनयोग्यत्वानि च संतोषादनुत्तम सुखलाभः कायेन्द्रियसिद्धिरशुद्धिक्षयात् तपसः स्वाध्यायादिष्टदेवता संप्रयोगः समाधिसिद्धिरीश्वर प्रणिधानात् स्थिरसुखमासनं प्रयत्नशैथिल्यानन्तसमापत्तिभ्यं ततो द्वन्द्वानभिघातः तस्मिन् सति श्वास प्रश्वासयोर्गतिविच्छेदः प्राणायामः बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसंख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तरविषयाक्षेपी चतुर्थः ततः क्षीयते प्रकाशावरणम् धारणा शुचयोग्यता मनसः स्वविषया संप्रयोगे चित्तस्य स्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः ततः परमावश्यतेन्द्रियाणाम् तृतीयोऽध्यायः विभूतिपादः देशबन्धश्चित्तस्य धारणा तत्र प्रत्ययैकतानथा ध्यानं तदेवार्थमात्र निर्भासं स्वरूपशून्यमिव समाधिः त्रयमेकत्र संयमः तज्जयात् प्रज्ञालोकः तस्य भूमिषु विनियोगः त्रयमन्तरङ्गं पूर्वेभ्यः तदपि बहिरङ्गं निर्बीजस्य व्युत्थान निरोध संस्कारयोरभिभव प्रादुर्भवौ निरोधक्षणचित्तान्वयो निरोध परिणामः तस्य प्रशान्तवाहिता संस्कारात् सर्वार्थतेकाग्रतयोः क्षयोदयौ चित्तस्य समाधिपरिणामः ततः पुनः शान्तोदितौ तुल्यप्रत्ययौ चित्तस्यैकाग्रता परिणामः एतेन भूतेन्द्रियेषु धर्मलक्षणावस्था परिणामा व्याख्याताः शान्तोदिताव्यपदेशधर्मानुपाती धर्मी क्रमान्यत्वं परिणामान्यत्वे हेतुः परिणामत्रयसंयमादतीतानागतज्ञानं शब्दार्थप्रत्ययानामितरेतराध्यासात् संकरस्तत्प्रविभागसंयमात् सर्वभूतरुत्तज्ञानम् संस्कारसाक्षात्करणात् पूर्वजातिज्ञानं प्रत्ययस्य परचित्तज्ञानं न तत्सालम्बनं तस्या विषयीभूतत्वात् कायरूपसंयमात् तद्ग्राह्यशक्तिस्तम्भे चक्षुः प्रकाशसंप्रयोगेऽन्तर्धानम् एतेन शब्दाद्यन्तर्धानमुक्तं वेदितव्यम्
सोपक्रमं निरुपक्रमं च कर्म तत्संयमादपरान्तज्ञानमरिष्टेभ्यो वा मैत्र्यादिषु बलानि बलेषु हस्तिबलादीनि प्रवृत्त्यालोकन्यासात् सूक्ष्मव्यवहितविप्रकृष्टज्ञानम् भुवनज्ञानं सूर्ये संयमात् चन्द्रे ताराव्यूहज्ञानं ध्रुवे तद्गतिज्ञानं नाभिचक्रे कायव्यूहज्ञानं कण्ठकूपे क्षुत्पिपासा निवृत्तिः कूर्मनाड्यं स्थैर्यं मूर्धज्योतिषि सिद्धदर्शनम् प्रातिभाद्वा सर्वं हृदये चित्तसंवित् सत्त्वपुरुषयोरत्यन्तासङ्कीर्णयोः प्रत्यया विशेषो भोगः परार्थत्वात् स्वार्थसंयमात् पुरुषज्ञानम् ततः प्रातिभश्रावणवेदनादर्शात् स्वादवर्ता जायन्ते ते समाधावुपसर्गा व्युत्थाने सिद्धयः बन्धकारणशैथिल्यात् प्रचारसंवेदना च चित्तस्य परशरीरावेशः उदनजया जलपुङ्गकण्ठकादिष्वसङ्ग उत्क्रान्तिश्च समानजया ज्वलनम् श्रोत्राकाशयो सम्बन्धसंयमद्दिव्यं श्रोत्रम् कायाकाशयो सम्बन्धसंयमा लघुतूलसमापत्तेश्चाकाशगमनम् बाहिरकल्पिता वृत्तिर्महाविदेहा ततः प्रकाशावरणक्षयः स्थूलस्वरूपसूक्ष्मान्वयार्थवत्वसंयमाद्भूतजयः ततो निमादिप्रादुर्भावः कायसम्पत्तद्धर्मानभिघातश्च रूपलावण्यबलवज्रसंहननत्वनिकायसम्पत् ग्रहणस्वरूपास्मितान्वयार्थवत्वसंयमादिन्द्रियजयः ततो मनोजवित्वं विकरणभावः प्रधानजयश्च सत्त्वपुरुषान्यताख्यातिमात्रस्य सर्वभावाधिष्ठातृत्वं सर्वज्ञातृत्वं च तद्वैराग्यादपि दोषबीजक्षये कैवल्यं स्थन्युपनिमन्त्रणे सङ्गस्मयाकरणं पुनरनिष्टप्रसङ्गात् क्षणतत्क्रमयोः संयमाद् विवेकजं ज्ञानं जातिलक्षणदेशैरन्यतानवच्छेदात् तुल्ययोस्ततः प्रतिपत्तिः तारकं सर्वविषयं सर्वथा विषयमक्रमं चेविवेकजं ज्ञानं सत्त्वपुरुषयो शुद्धिसाम्ये कैवल्यमिति। चतुर्थोऽध्यायः कैवल्यपादः जन्मौषधिमन्त्रतपःसमाधिजा सिद्धयः जात्यन्तरपरिणामः प्रकृत्या पुरात् निमित्तमप्रयोजकं प्रकृतीनं वरनभेदस्तु ततः क्षेत्रिकवत् निर्माणचित्तान्यस्मितामात्रात् प्रवृत्तिभेदे प्रयोजकं चित्तमेकमनेकेषाम् तत्र ध्यनजमनाशयं कर्मा शुक्ला कृष्णं योगिनस्त्रिविधमितरेषाम् ततस्तद्विपाकानुगुणानामेवाभिव्यक्तिर्वासनानं
जाति देश काल व्यवहितानामप्यानन्तैर्यं स्मृति संस्कारयोरेकरूपत्वात् तासामनादित्वं चाशिषो नित्यत्वात् हेतुफलाश्रयालम्बने सङ्गृहीतत्वादेशामभावे तदभावः अतीतानागतं स्वरूपतोऽस्त्यद्वभेदात् धर्माणां ते व्यक्तसूक्ष्मगुणात्मानः परिणमेकत्वाद्वस्तुतत्त्वं वस्तु सम्ये चित्तभेदात् तयोर्विभक्तः पन्थाः न चैकचित्ततन्त्रं वस्तु तदप्रमाणकं तदा किं स्यात् तदुपरागापेक्षित्वात् चित्तस्य वस्तु ज्ञाताज्ञातं सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभुः पुरुषस्य परिणमित्वात् न तत्स्वाभासन्दृश्यत्वात् एकसमये चोभयानवधारणं चित्तान्तरदृश्ये बुद्धिबुद्धेरतिप्रसङ्गस्मृतिसङ्करश्च चितेरप्रतिसङ्क्रमायास्तदाकारपत्तौ स्वबुद्धिसंवेदनं द्रष्टृदृश्ययोपरक्तं चित्तं सर्वार्थं तदसङ्ख्येयवासनाभिश्चित्रमपि परार्थं संहत्यकारित्वात् विशेषदर्शिन आत्मभावभावनानिवृत्तिः तदा विवेकनिम्नं कैवल्यप्राग्भारं चित्तं तच्चिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः हानमेषं क्लेशवदुक्तं प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातिर्धर्ममेघः समाधिः ततः क्लेशकर्मनिवृत्तिः तदा सर्वावरणमवापेत्तस्य ज्ञानस्यानन्त्यान्येयमल्पम् ततः कृतार्थानं परिणमक्रमसमाप्तिर्गुणानां क्षणप्रतियोगी परिणमापरन्तनिर्ग्राह्य क्रमः पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वाचितिशक्तिरिति। ॐ